ओम श्री गणेशाय नमः। श्री आदित्याय नमः। ओम ततो युद्ध परिश्रांतं समरे चिंतया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां देवतेश्च समागम्य दुष्टमभ्यागतो रणम् उपगम्य बभ्रुद्राम मगयस्तो भगवस्तदा रामं रामं महाबाहो शृणं गुह्या सनातनं येन सर्वानिरीन्वत्स समरे विजयस्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपं नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूज्यश्व विश्ववन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्रोष तेजस्वी रश्मिभावनः एषं देवासुरगणान् लोकान् पाति गवस्तिभिः एषं ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो पाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्वहि प्राणः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सवितः सूर्यः खगः पूखा गवस्तिमान् सुवर्णसदृशोभानो हिरण्यरेतादिवाकरः हरिदस्वः सहचारी सप्तसप्तिमिरिचीन्मान् तिमिरोन्मन्मथः शम्भो तुष्टामार्कण्डोकोपसामान् हिरण्यगर्भः शिशिरस्तो पनो हस्वकरो रविः अग्निगर्भोदितेः पुत्रः शङ्खशिशिरनाशनः व्योममानाथस्तम्भो भेदी ऋग्यजुसामपारगः धनभ्रष्टारपां मित्रो विन्ध्यवित्थिलपङ्गवम् अपापी मण्डली मृत्यो पिङ्गलः सर्वतापनः कविर्विश्वो महातेजो रक्तः सर्वभवोद्भवः नक्षत्रग्रहतारा माणाधिपो विश्वभावनः तेजसामपि तेजोसि द्वादशात्मान्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मोशानाच्युतसेया सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वसुपे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिखांपतये नमः तप्तचामीकराभाय
हरये विश्वकर्मणे नमस्तमोभिघ्नाय रुचये लोकसाक्षिणे नाशत्येव विभूतं तमेवं सृजति प्रभुः पायत्येष तपस्येय वर्षत्येष गवस्तिभिः एषं सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देव्याश्च चक्रवेतश्व क्रतूतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभु येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः काश्चित् नावसीदति राघव पूजयास्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वयजयिष्यसि एवमुक्ता ततो गत्यो जगामं स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोकोऽभवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यः प्रोक्षजपेद परं हर्षमवाप्नवान् तीराचर्यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हतास्मा जयार्थसमुपागतं सर्वयत्नेन महता वर्ततस्य वधेभवत् अथ रविरविन्दनिरक्ष्य रामं मुदिता मनः परमं हृष्यमाणा निशिचरपतिसंक्षयं विदित्य सुरगणमध्यगतो वचस्तरेति। ओम जय जय श्री वाल्मीकि रामायणे युद्धकांडे अगत्य प्रोक्त आदित्य हृदय स्तोत्रम संपूर्णम्। ओम श्री गणेशाय नमः। श्री आदित्याय नमः। ओम ततो युद्ध परिश्रांतं समरे चिंतया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां देवतेश्च समागम्य दुष्टमभ्यागतो रणम् उपगम्य बभ्रुद्राम मगयस्तो भगवस्तदा रामं रामं महाबाहो शृणं गुह्या सनातनं येन सर्वानिरीन्वत्स समरे विजयस्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यश्व विश्ववन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्रोष तेजस्वी रश्मिभावनः एषं देवासुरगणान् लोकान् पाति गवस्तिभिः एषं ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमोः पाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः
वायुर्वहि प्राणः प्राणो ऋतुकर्ता प्रभाकरः आदित्यः सवितः सूर्यः खगः पूखा गवस्तिमान् सुवर्णसदृशो भानो हिरण्यरेता दिवाकरः हरिदस्वः सहचारी सप्तसप्तिमिरिचीन्मान् तिमिरोन्मन्मथः शम्भो तुष्टा मार्कण्डोकोपसामान् हिरण्यगर्भः शिशिरस्तो पनो हस्वकरो रविः अग्निगर्भोदितेः पुत्रः शङ्कः शिशिरनाशनः व्योममानाथस्तम्भो भेदी ऋग्यजुसामपारगः धनभ्रष्टारपां मित्रो विन्ध्यवित्थिलपङ्गवम् अपापी मण्डली मृत्यु पिङ्गलः सर्वतापनः कविर्विश्वो महात्तेजो रक्तः सर्वभवोद्भवः नक्षत्रगहत्तारा माणाधिपो विश्वभावनः तेजसामपि तेजोसि द्वादशात्मान्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ब्रह्मोशानाच्युतसेया सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वसुपे नमः तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिखांपतये नमः तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिन्नाय रुचये लोकसाक्षिणे नाशत्येव विभूतं तमेवं सृजति प्रभुः पायत्येषः तपस्येय वर्षत्येष गवस्तिभिः एषं सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देव्याश्च चक्रवेतश्व क्रतुतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभु येन मापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः काश्चित् नावसीदति राघव पूजयास्वेनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं त्वया जयिष्यसि एवमुक्ता ततो गत्यो जगामं स यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यः प्रोक्षजपेद परं हर्षमवाप्नवान् तीराचर्यशुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हतास्मा
जयार्थसमुपागतं सर्वयत्नेन महता वर्ततस्य वदेभवत् अथ रविरविन्दनिरक्ष्य रामं मुदिता मनः परमं ह्रयष्यमाणा निशिचरपतिसंक्षयं विदित्य सुरगणमध्यगतो वचस्तरेति। ओम जय जय श्री वाल्मीकि रामायणे युद्धकांडे अगत्य प्रोक्त आदित्य हृदय स्तोत्रम संपूर्णम्। ओम श्री गणेशाय नमः। श्री आदित्याय नमः। ओम ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितां देवतैश्च समागम्य दुष्टमभ्यागतो रणम् उपगम्य बभ्रुयिद्राम मगयस्तो भगवस्तदा रामं रामं महाबाहो शृणं गुह्या सनातनं येन सर्वानिरीन्वत्स समरे विजयस्यसे आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपं नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूज्यस्व विश्ववन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्रोष तेजस्वी रश्मिभावनः एषं देवासुरगणान् लोकान् पाति गवस्तिभिः एषं ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमोः पाम्पतिः पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्वहि प्राणः प्राण ऋतुकर्ता प्रभाकरः आदित्यः सवितः सूर्यः खगः पूखा गवस्तिमान् सुवर्णसदृशो भानो हिरण्यरेता दिवाकरः हरिदस्वः सहचारी सप्तसप्तिमिरिचीन्मान् तिमिरोन्मन्मथः शम्भो तुष्टा मार्कण्डोकोपसामान् हिरण्यगर्भः शिशिरस्तो पनो हस्वकरो रविः अग्निगर्भोदितेः पुत्रः शङ्कः शिशिरनाशनः व्योममानाथस्तम्भो भेदी ऋग्यजुसामपारगः धनभ्रष्टारपां मित्रो विन्ध्यवित्थिलपङ्गवम् अपापी मण्डली मृत्यो पिङ्गलः सर्वतापनः कविर्विश्वो महातेजो रक्तः सर्वभवोद्भवः नक्षत्रग्रहतारा माणाधिपो विश्वभावनः तेजसामपि तेजोसि द्वादशात्मान्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः
नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचंडाय नमोस्तुते। ब्रह्मोसानाच्युतसेया सूरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वसुफे नमः। तमोघ्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिखांपतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिघ्नाय रुचये लोकसाक्षिणे। नाशत्येव विभूतं तमेवं सृजति प्रभुः पायत्येष तपस्येय वर्षत्येष गवस्तिभिः। एषं सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देव्याश्च चक्रवेतश्व क्रतूतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमप्रभु। येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः काश्चित् नावसीदति राघव। पूजयास्वेनमेकाग्रो देवदेवं जगत्पतिम्। एतत् त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वयजयिष्यसि। एवमुक्ता ततो गत्यो जगामं स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोकोऽभवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यः प्रोक्षजपेद परं हर्षमवाप्नवान्। तीराचर्यशुचिर्भूत्वा धनुराधाय वीर्यवान्। रावणं प्रेक्ष्य हतात्मा जयार्थं समुपागतम्। सर्वयत्नेन महता वर्ततस्य वधेऽभवत्। अथ रविरविन्दनिरीक्ष्य रामं मुदिता मनः परमं हृष्यमाणा। निशिचरपतिसंक्षयं विदित्य सुरगणमध्यगतो वचस्तरेति। ओम जय जय श्री वाल्मीकि रामायणे युद्धकांडे अगस्त्य प्रोक्त